प्रमणं वन्दे लक्ष्मीनाथ समारम्भां नाथयामुनमध्यमामस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां योनित्यमच्युतपदां भुजयुग्मरुक्मं व्यामोहदत्सवितराणि अस्मद्गुरो भगवतो जयैकसिन्धो रामानुजचरणौ शरणं प्रपद्ये मातापिता युवतया विभूति धम्मं वेमणियमेन मदन्वयानाम् कुलाभिरामं श्रीमत्तदङ्ग्रीगणं प्रणमामि मूर्धना भूतं तिरस्कमहदात्मयवट्टनाद श्रीभक्तिदान गुणशेखर योगिमाहान् भक्ताङ्ग्रेण मदगालेन्द्रमिश्रा श्रीमत्पराङ्कुलमुनिं प्रणतोऽस्मिनित्यं गम्भीरवीर इरङ्गिरे अन्वेदहरिहरिताय मुत्तकायेर कलामल्लै भूतात्तान् நங்கள் பணியமரர் கோமான் புரிவார் புகப்பெருவர் துளங்களிலே தாத்தே நல்லமரர் கோமான் நகரில் நான் மலர் கொண்டு ஆங்கே திகழும் மணிவயிரம் சேகரில்லா பைங்கமலமேலே பணிந்தேன் பணிமலராய் அங்கம் வளம் கொண்டான் அன்னலந்தாய் போல प्रजा अन्वसृज्यन्ता सोऽस्य प्रजाभिरपाक्रामत् तमवरुधन्नाशक्नोत् सोऽग्निरुपारमतातापि वैश्य प्रजापतिरिति कृतमभवत् यस्य दक्षिणतः केशा उन्मृष्टाः ज्येष्ठलक्ष्मी प्रजापत्येत्याहुः यत्र रातादुदपृष्टा तस्मात्
ते केशा न सन्ति तदग्नौ प्रागृह्णात् तद्यचिकित्सत् जुहवानी माहौषा चिकित्सायै जन्मा एवं विद्वानुविचिकित्सति वसीय एव चेतयते अभ्यवदज्जुहुदीति सोऽब्रवीत् स्वैव देवादित्यब्रवीत् स्वाहेति स्वाहाकारस्य जन्म स्वाहाकारस्य जन्म वेद करोति स्वाहाकारेण वीर्यम् एवं विदुष स्वाहाकारेण जुह्वति भोगायैवास्य हुतं भवति तस्या आहुत्यै पुरुषमसृजत द्वितीयमजुः अश्वमसृजत द्वितीयमजुः कलामसृजत प्रथमजुः मसृजत प्रथममजुः सोजामसृजत आहुतिभिर्वै मा प्रोदीति प्रजापतिं पुनः प्राविशत् प्रजापतिरब्रवीत् जायस्वेति भागधेयमभिजयिष्य इति दुःखमेवेदगोः जाता इत्यब्रवीत् भागधेयमभ्यजायत यदग्निहोत्रं तस्मादग्निहोत्रमुच्यते यमानमादित्यो ब्रवीत् आहौषी उभयोर्वैनवेददिति होष्यन्तीति सायमेव तुभ्यं जुहान् धर्मह्यमित्यब्रवीत् तस्मादग्नये सायकं हूयते सूर्याय प्रातः रात्रिः पथायन्ति यन्ति पथा तत्तत्पथायन्ति पथायन्ति यन्ति पथा पथायन्ति समानगो समानयन्ति पथा पथायन्ति समानम् यन्ति समानगो समानयन्ति यन्ति समानगो साम साम समानयन्ति यन्ति समानगो साम समानगो साम साम समानगो समानगो साम भवति भवति साम समानगो समानगो साम भवति साम भवति भवति साम साम भवति देवलोको देवलोको भवति साम साम भवति देवलोकः देवलोको देवलोको भवति भवति देवलोको वै वै देवलोको भवति भवति देवलोको वै देवलोको वै वै देवलोको देवलोको वै साम साम वै देवलोको देवलोको वै साम देवलोक इति देवालोकः वै साम साम वै वै साम देवलोकात् देवलोकात् साम वै वै साम देवलोकात् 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 साम साम देवलोकादेवैव देवलोकात् साम साम देवलोकादेवा देवलोकादेवैव देवलोकात् देवलोकादेवनैव देवलोकात् देवलोकादेवन देवलोकादिति देवालोकात् देवनैवैव नयन्ति यन्ति नैवैव नयन्ति नयन्ति यन्ति न नयन्त्यन्या अन्या अन्या अन्यायन्ति न नयन्त्यन्या अन्याः अन्यायन्ति यन्त्यन्यान्यार्चर्चोऽन्यान्यायन्ति यन्यन्यान्यार्चः अन्यार्चर्चोऽन्या अन्या अन्या अन्यार्चो भवन्ति भवन्तिर्चोऽन्या अन्या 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 ऋचो भवन्ति अन्या इत्यन्याः भवन्ति भवन्तिर्चर्चो भवन्ति मनुष्यलोको मनुष्यलोको भवन्तिर्चर्चो भवन्ति मनुष्यलोकः भवन्ति मनुष्यलोको मनुष्यलोको भवन्ति भवन्ति मनुष्यलोको वै वै मनुष्यलोको भवन्ति भवन्ति मनुष्यलोको वै मनुष्यलोको वै वै मनुष्यलोको मनुष्यलोको वार्चर्चो वै मनुष्यलोको मनुष्यलोको वार्चः मनुष्यलोक इति मनुष्यलोकः वार्चर्चो वै वार्चो मनुष्यलोकान् मनुष्यलोकार्चो वै वार्चो मनुष्यलोकात् मनुष्यलोकान् मनुष्यलोकादृजर्जो मनुष्यलोकादेवैव मनुष्यलोकादृजर्जो मनुष्यलोकादेव मनुष्यलोकादेव
यमन्यमेवैव मनुष्यलोकान् मनुष्यलोकादेवान्यमन्यमन्यमन्यमेव मनुष्यलोकान् मनुष्यलोकादेवान्यमन्यम् मनुष्यलोकादिति मनुष्यलोकादेवान्यमन्यमन्यमन्यमेवैवान्यमन्यम् देवलोकम् देवलोकमन्यमन्यमेवैवान्यमन्यम् देवलोकम् अन्यमन्यम् देवलोकम् देवलोकमन्यमन्यमन्यमन्यम् देवलोकमभ्यारोहन्तो देवलोकमन्यमन्यमन्यमन्यम् देवलोकमभ्यारोहन्तः अन्यमन्यमित्यन्यम् अन्यम् देवलोकमभ्यारोहन्तो देवलोकम् देवलोकमभ्यारोहन्तो यन्ति यन्त्यभ्यारोहन्तो देवलोकम् देवलोकमभ्यारोहन्तो यन्ति देवलोकमिति देवा लोकम् भ्यारोहन्तो यन्ति यन्त्यभ्यारोहन्तो यन्त्यभिवर्तो यन्त्यभ्यारोहन्तो यन्त्यभिवर्तः आरोहन्त इत्यभि आरोहन्तः यन्त्यभिवर्तो यन्ति यन्त्यभिवर्तो ब्रह्मसाममभिवर्तो यन्ति यन्त्यभिवर्तो ब्रह्मसामम् अभिवर्तो ब्रह्मसाममभिवर्तो ब्रह्मसामम् भवति ब्रह्मसाममभिवर्तो ब्रह्मसामम् भवति अभिवर्त इत्यभिवर्तः ब्रह्मसामम् भवति ब्रह्मसामम् भवति सुवर्गस्य भवति ब्रह्मसामम् भवति सुवर्गस्य ब्रह्मसाममिति ब्रह्मसामम् भवति सुवर्गस्य भवति सुवर्गस्य लोकस्य सुवर्गस्य भवति सुवर्गस्य लोकस्य सुवर्गस्य लोकस्याभिवृत्यै लोकस्य सुवर्गस्य लोकस्याभिवृत्यै सुवर्गस्येति सुवहागस्य लोकस्याभिवृत्यै लोकस्याभिवृत्या अभिजिदभिवृत्यै लोकस्याभिवृत्या अभिवृत्या अभिजित् भवति भवत्यभिजिदभिवृत्या अभिजित् भवति अभिवृत्या इत्यभिवृत्यै भवति सुवर्गस्य भवत्यभिजिदभिजित् भवति सुवर्गस्य सुवर्गस्य भवति सुवर्गस्य लोकस्य सुवर्गस्य भवति सुवर्गस्य लोकस्य सुवर्गस्य लोकस्याभिजित्यै लोकस्य सुवर्गस्य लोकस्याभिजित्यै सुवर्गस्येति सुमहागस्य अभिजित्यै लोकस्याभिजित्यै विश्वजिदभिजित्यै लोकस्याभिजित्यै विश्वजिदभिजित्या अभिजित्यै विश्वजित् भवति विश्वजिदभिजित्या अभिजित्यै विश्वजित् भवति अभिजित्या इत्यभिजित्यै भवति विश्वजित् भवति विश्वस्य भवति विश्वजित् भवति विश्वस्य विश्वस्य भवति विश्वस्य जित्यै विश्वस्य भवति विश्वस्य जित्यै विश्वस्य जित्यै मासि जित्यै विश्वस्य जित्यै मासि जित्यै मासि पृष्ठानि मासि जित्यै मासि पृष्ठानि पृष्ठानि मासि पृष्ठान्युपोपृष्ठानि मासि पृष्ठान्युप मासीति मासी पृष्ठान्युपोपृष्ठानि पृष्ठान्युपयन्ति यन्त्युपपृष्ठानि पृष्ठान्युपयन्ति यन्त्युपोपयन्ति मासि यन्त्युपोपयन्ति मासि यन्ति अधिग्राह्य मासि यन्ति मासि अधिग्राह्य
अतिग्राह्य मासि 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 मास्त्यतिग्राह्य गृह्यन्ते गृह्यन्तेऽतिग्राह्य मासि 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 मास्त्यतिग्राह्य गृह्यन्ते मासि मासीति मासि मासि अतिग्राह्य गृह्यन्ते गृह्यन्तेऽतिग्राह्य अतिग्राह्य गृह्यन्ते मासि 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 गृह्यन्तेऽतिग्राह्य अतिग्राह्य गृह्यन्ते मासि मासि ग्राह्य विद्यति ग्राह्या गृह्यन्ते मासि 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 गृह्यन्ते मासि मास्येवैव मासि मासि ते गृह्यन्ते मासि मास्येव मास्येवैव मासि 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 मास्येव वीर्यं वीर्यमेव मासि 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 मास्येव वीर्यम् मासि मासीति मासि मासि एव वीर्यं वीर्यमेवैव वीर्यं दधति दधति वीर्यमेवैव वीर्यं दधति वीर्यं दधति दधति वीर्यं वीर्यं दधति मासां मासां दधति वीर्यं वीर्यं दधति दधति मासां मासां दधति दधति मासां प्रतिष्ठित्यै प्रतिष्ठित्यै मासां दधति दधति मासां प्रतिष्ठित्यै मासां प्रतिष्ठित्यै प्रतिष्ठित्यै मासां मासां प्रतिष्ठित्य उपरिष्टादुपरिष्टात् प्रतिष्ठित्यै मासां मासां प्रतिष्ठित्य उपरिष्टात् प्रतिष्ठित्या उपरिष्टादुपरिष्टात् प्रतिष्ठित्यै प्रतिष्ठित्या उपरिष्टान् मासां मासामुपरिष्टात् प्रतिष्ठित्यै प्रतिष्ठित्या उपरिष्टान् मासान् प्रतिष्ठित्य इति प्रतिष्ठित्यै उपरिष्टान् मासां मासामुपरिष्टादुपरिष्टान् मासां पृष्ठानि पृष्ठानि मासामुपरिष्टादुपरिष्टान् मासां पृष्ठानि मासां पृष्ठानि पृष्ठानि मासां मासां पृष्ठान्युपोपपृष्ठानि मासां मासां पृष्ठान्युपोपपृष्ठानि पृष्ठान्युपयन्ति यन्त्युपपृष्ठानि पृष्ठान्युपयन्ति उपयन्ति यन्त्युपोपयन्ति तस्मात् तस्मात् यन्त्युपोपयन्ति तस्मात् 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 यन्ति यन्ति तस्मादुपरिष्टादुपरिष्टात् तस्मात् यन्ति यन्ति तस्मादुपरिष्टात् तस्मादुपरिष्टादुपरिष्टात् तस्मात् तस्मादुपरिष्टादोषधय ओषधय उपरिष्टात् तस्मात् तस्मादुपरिष्टादोषधयः उपरिष्टादोषधय ओषधय उपरिष्टादुपरिष्टादोषधय फलं फलमोषधय उपरिष्टादुपरिष्टादोषधय फलम् ओषधयः फलं फलमोषधय ओषधयः फलं गृह्णन्ति गृह्णन्ति फलमोषधय ओषधय फलं गृह्णन्ति फलं गृह्णन्ति गृह्णन्ति फलं फलं गृह्णन्ति गृह्णन्तीति गृह्णन्ति येषु लोकेषु मृत्योन्वयत्ताभ्यो यदाहुतीर्न जुहुयात् लोकेन मृत्युर्विन्दे मृत्यवे स्वाहा मृत्यवे स्वाहेत्यभिपूर्वमाहुतीर्जुहोति लोकादेव मृत्युमवयजते नैनं लोके लोके मृत्युर्विन्दति मुष्मै स्वाहा मुष्मै स्वाहेति जुह्वत् सञ्चक्षीता अहं मृत्युममित्रं कुर्वीरा मृत्यवे स्वाहेत्येकस्मा एवैकाञ्जुहुयात् एवमुष्मिन् लोके मृत्युः मृत्युरेवामेवामुष्मिन् लोके वयजते हत्यायै स्वाहेत्यवभृत आहुतिञ्जुहोति भ्रूणहत्यामेवावयजते भ्रूणहत्या पात्र्याथ यज्ञे विक्रियत इति मृत्युर्वा अन्यो भ्रूणहत्याया इत्याहुः भ्रूणहत्या वाव मृत्युरिति भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिं जुहोति मृत्युमेवाहुत्या दर्पयित्वा परिपाणं कृत्वा भ्रूणघ्ने भेषजं करोति एकादो ह वै मुण्डिभावुदन्यवः भ्रूणहत्यायै प्रायश्चित्तिं विदाञ्चकार यो हास्यापि प्रजायां ब्राह्मणगो हन्ति सर्वस्मै तस्मै भेषजं करोति शुम्भकाय
स्वाहेत्यवभृत उत्तमामाहुतिं जुहोति वरुणो वै जुम्बकः तद एव वरुणमवयजते फलधेर्विक्लिनस्य शुक्लस्य पिङ्गाक्षस्य मूर्धन्यः